दिवे त्रिपादोर्ध्वेत् पुरुषः पादोस्सेह भवात् पुनः ततो विश्वव्यक्रामत्साशनानशने अभि तस्माद् विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्छत् पश्चात् भूमि मधो पुरः यत्पुरुषेण घृतं मिमीक्षे घृतमस्य योनिर्घृते श्रीतो घृतमुपस्य धाम अनुस्वधामावः मादयस्व स्वाह कृतं वृषभवक्षे हव्यं स्थापितदेवताभ्यं नमः घृतस्नानं समर्पयामि घृतस्मधो वातारुतायते मधुक्षरन्ते सिन्धवः मार्द्वेनवः सन्तोषते मधो नक्तमुतोषजो मधुमत्पार्थिवं रजः मधोदौरस्तु नः पिता मधमान्नो वनस्पतिर्मधुमाग्नुम् अस्तु सूर्यः माद्विर्गावो भवन्तु नः स्थापितदेवताभ्यं नमः मधुस्नानं समर्पयामि स्वादुः भवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहृतो नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाम् अदाभ्यः स्थापितदेवताभ्यं नमः शर्करास्नानं समर्पयामि ಇನ್ನೊಂದು ಎರಡು ಸಲ ಹಾಕಿಬಿಟ್ಟು शर्करास्नानं समर्पयामि फलनीराफल पुष्पायाश्च पुष्पिणिः बृहस्पते प्रसूतास्तान मुञ्चन्तं मसः स्थापितदेवताभ्यं नमः महाफलोदकेन स्नानं समर्पयामि